श्रीसङ्कष्टनाशनं विष्णोस्तोत्रं नारद उवाच। पुनर्दैत्यं समायान्तं दृष्ट्वा देवाः सवासवाः भयप्रकम्पिताः सर्वे विष्णुं स्तोतुं प्रचक्रमुः। देवा ऊचुः नमोऽस्य कूर्मादिनानास्वरूपैः सदा भक्तकार्योद्यतायार्तिहन्त्रे विधात्रादिसर्गस्थितिध्वंसकर्त्रे गदाशङ्खपद्मारिहस्ताय तेस्तु रमावल्लभायासुराणां निहन्त्रे भुजङ्गारियानाय पीताम्बराय मखादिक्रियापाककर्त्रे विकर्त्रे शरण्याय तस्मै नतः स्मो नतः स्मः। नमो दैत्यसन्तार्पितामर्त्यदुःखा चलध्वंसदम्भोलये विष्णवे ते भुजङ्गेश तल्पेश यायार्कचन्द्र द्विनेत्राय तस्मै नतः स्मो नतः स्मः। नारद उवाच। सङ्कष्टनाशनं नाम स्तोत्रमेतत्पठेन्नरः स कदाचिन्न सङ्कष्टैः पीड्यते कृपया हरेः। श्रीपद्मपुराणे पृथुनारदसंवादे सङ्कटनाशनं नाम विष्णुस्तोत्रं श्रीविष्णोर्पणमस्तु। ॐ श्रीविष्णवे नमः। श्रीसङ्कष्टनाशनं विष्णुस्तोत्रं नारद उवाच। पुनर्दैत्यं समायान्तं दृष्ट्वा देवाः सवासवाः भयप्रकम्पिताः सर्वे विष्णुं स्तोतुं प्रचक्रमुः। देवा ऊचुः नमोऽस्य कूर्मादिनानास्वरूपैः सदा भक्तकार्योद्यतायार्तिहन्त्रे विधात्रादिसर्गस्थितिध्वंसकर्त्रे गदाशङ्खपद्मारिहस्ताय तेस्तु रमावल्लभायासुराणां निहन्त्रे भुजङ्गारियानाय पीताम्बराय मखादिक्रियापाककर्त्रे विकर्त्रे शरण्याय तस्मै नतः स्मो नतः स्मः। नमो दैत्यसन्तार्पितामर्त्यदुःखा चलध्वंसदम्भोलये विष्णवे ते भुजङ्गेश तल्पेश यायार्कचन्द्र द्विनेत्राय तस्मै नतः स्मो नतः स्मः। नारद उवाच। सङ्कष्टनाशनं नाम स्तोत्रमेतत्पठेन्नरः स कदाचिन्न सङ्कष्टैः पीड्यते कृपया हरेः। श्रीपद्मपुराणे पृथुनारदसंवादे सङ्कटनाशनं नाम विष्णुस्तोत्रं श्रीविष्णोर्पणमस्तु। ॐ श्रीविष्णवे नमः। श्रीसङ्कष्टनाशनं विष्णुस्तोत्रं नारद उवाच। पुनर्दैत्यं समायान्तं दृष्ट्वा देवाः सवासवाः भयप्रकम्पिताः सर्वे विष्णुं स्तोतुं प्रचक्रमुः। देवा ऊचुः नमोऽस्य कूर्मादिनानास्वरूपैः सदा भक्तकार्योद्यतायार्तिहन्त्रे विधात्रादिसर्गस्थितिध्वंसकर्त्रे गदाशङ्खपद्मारिहस्ताय तेस्तु रमावल्लभायासुराणां निहन्त्रे भुजङ्गारियानाय पीताम्बराय मखादिक्रियापाककर्त्रे विकर्त्रे शरण्याय तस्मै नतः स्मो नतः स्मः। नमो दैत्यसन्तार्पितामर्त्यदुःखा चलध्वंसदम्भोलये विष्णवे ते भुजङ्गेश तल्पेश यायार्कचन्द्र द्विनेत्राय तस्मै नतः स्मो नतः स्मः। नारद उवाच। सङ्कष्टनाशनं नाम स्तोत्रमेतत्पठेन्नरः स कदाचिन्न सङ्कष्टैः पीड्यते कृपया हरेः। श्रीपद्मपुराणे पृथुनारदसंवादे सङ्कटनाशनं नाम विष्णुस्तोत्रं श्रीविष्णोर्पणमस्तु। ॐ श्रीविष्णवे नमः। श्रीसङ्कष्टनाशनं विष्णुस्तोत्रं नारद उवाच। पुनर्दैत्यं समायान्तं दृष्ट्वा देवाः सवासवाः
भयप्रकम्पिताः सर्वे विष्णुं स्तोतुं प्रचक्रमुः। देवा ऊचुः नमोऽस्य कूर्मादिनानास्वरूपैः सदा भक्तकार्योद्यतायार्तिहन्त्रे विधात्रादिसर्गस्थितिध्वंसकर्त्रे गदाशङ्खपद्मारिहस्ताय तेस्तु रमावल्लभायासुराणां निहन्त्रे भुजङ्गारियानाय पीताम्बराय मखादिक्रियापाककर्त्रे विकर्त्रे शरण्याय तस्मै नतः स्मो नतः स्मः। नमो दैत्यसन्तार्पितामर्त्यदुःखा चलध्वंसदम्भोलये विष्णवे ते भुजङ्गेश तल्पेश यायार्कचन्द्र द्विनेत्राय तस्मै नतः स्मो नतः स्मः। नारद उवाच सङ्कष्टनाशनं नाम स्तोत्रमेतत्पठेन्नरः स कदाचिन्न सङ्कष्टैः पीड्यते कृपया हरेः। श्रीपद्मपुराणे पृथुनारदसंवादे सङ्कटनाशनं नाम विष्णुस्तोत्रम्। श्रीविष्णोर्पणमस्तु। ॐ श्रीविष्णवे नमः। श्रीसङ्कष्टनाशनं विष्णुस्तोत्रम्। नारद उवाच पुनर्दैत्यं समायान्तं दृष्ट्वा देवाः सवासवाः भयप्रकम्पिताः सर्वे विष्णुं स्तोतुं प्रचक्रमुः। देवा ऊचुः नमोऽस्य कूर्मादिनानास्वरूपैः सदा भक्तकार्योद्यतायार्तिहन्त्रे विधात्रादिसर्गस्थितिध्वंसकर्त्रे गदाशङ्खपद्मारिहस्ताय तेस्तु रमावल्लभायासुराणां निहन्त्रे भुजङ्गारियानाय पीताम्बराय मखादिक्रियापाककर्त्रे विकर्त्रे शरण्याय तस्मै नतः स्मो नतः स्मः। नमो दैत्यसन्तार्पितामर्त्यदुःखा चलध्वंसदम्भोलये विष्णवे ते भुजङ्गेश तल्पेश यायार्कचन्द्र द्विनेत्राय तस्मै नतः स्मो नतः स्मः। नारद उवाच सङ्कष्टनाशनं नाम स्तोत्रमेतत्पठेन्नरः स कदाचिन्न सङ्कष्टैः पीड्यते कृपया हरेः। श्रीपद्मपुराणे पृथुनारदसंवादे सङ्कटनाशनं नाम विष्णुस्तोत्रम्। श्रीविष्णोर्पणमस्तु। ॐ श्रीविष्णवे नमः। श्रीसङ्कष्टनाशनं विष्णुस्तोत्रम्। नारद उवाच पुनर्दैत्यं समायान्तं दृष्ट्वा देवाः सवासवाः भयप्रकम्पिताः सर्वे विष्णुं स्तोतुं प्रचक्रमुः। देवा ऊचुः नमोऽस्य कूर्मादिनानास्वरूपैः सदा भक्तकार्योद्यतायार्तिहन्त्रे विधात्रादिसर्गस्थितिध्वंसकर्त्रे गदाशङ्खपद्मारिहस्ताय तेस्तु रमावल्लभायासुराणां निहन्त्रे भुजङ्गारियानाय पीताम्बराय मखादिक्रियापाककर्त्रे विकर्त्रे शरण्याय तस्मै नतः स्मो नतः स्मः। नमो दैत्यसन्तार्पितामर्त्यदुःखा चलध्वंसदम्भोलये विष्णवे ते भुजङ्गेश तल्पेश यायार्कचन्द्र द्विनेत्राय तस्मै नतः स्मो नतः स्मः। नारद उवाच सङ्कष्टनाशनं नाम स्तोत्रमेतत्पठेन्नरः स कदाचिन्न सङ्कष्टैः पीड्यते कृपया हरेः। श्रीपद्मपुराणे पृथुनारदसंवादे सङ्कटनाशनं नाम विष्णुस्तोत्रम्। श्रीविष्णोर्पणमस्तु। ॐ श्रीविष्णवे नमः। श्रीसङ्कष्टनाशनं विष्णुस्तोत्रम्। नारद उवाच पुनर्दैत्यं समायान्तं दृष्ट्वा देवाः सवासवाः भयप्रकम्पिताः सर्वे विष्णुं स्तोतुं प्रचक्रमुः। देवा ऊचुः नमोऽस्य कूर्मादिनानास्वरूपैः
सदा भक्तकार्योद्यतायार्तिहन्त्रे विधात्रादिसर्गस्थितिध्वंसकर्त्रे गदाशङ्खपद्मारिहस्ताय तेस्तु रमावल्लभायासुराणां निहन्त्रे भुजङ्गारियानाय पीताम्बराय मखादिक्रियापाककर्त्रे विकर्त्रे शरण्याय तस्मै नतः स्मो नतः स्मः। नमो दैत्यसन्तार्पितामर्त्यदुःखा चलध्वंसदम्भोलये विष्णवे ते भुजङ्गेश तल्पेश यायार्कचन्द्र द्विनेत्राय तस्मै नतः स्मो नतः स्मः। नारद उवाच सङ्कष्टनाशनं नाम स्तोत्रमेतत्पठेन्नरः स कदाचिन्न सङ्कष्टैः पीड्यते कृपया हरेः। श्रीपद्मपुराणे पृथुनारदसंवादे सङ्कटनाशनं नाम विष्णुस्तोत्रम्। श्रीविष्णोर्पणमस्तु। ॐ श्रीविष्णवे नमः। श्रीसङ्कष्टनाशनं विष्णुस्तोत्रम्। नारद उवाच पुनर्दैत्यं समायान्तं दृष्ट्वा देवाः सवासवाः भयप्रकम्पिताः सर्वे विष्णुं स्तोतुं प्रचक्रमुः। देवा ऊचुः नमोऽस्य कूर्मादिनानास्वरूपैः सदा भक्तकार्योद्यतायार्तिहन्त्रे विधात्रादिसर्गस्थितिध्वंसकर्त्रे गदाशङ्खपद्मारिहस्ताय तेस्तु रमावल्लभायासुराणां निहन्त्रे भुजङ्गारियानाय पीताम्बराय मखादिक्रियापाककर्त्रे विकर्त्रे शरण्याय तस्मै नतः स्मो नतः स्मः। नमो दैत्यसन्तार्पितामर्त्यदुःखा चलध्वंसदम्भोलये विष्णवे ते भुजङ्गेश तल्पेश यायार्कचन्द्र द्विनेत्राय तस्मै नतः स्मो नतः स्मः। नारद उवाच सङ्कष्टनाशनं नाम स्तोत्रमेतत्पठेन्नरः स कदाचिन्न सङ्कष्टैः पीड्यते कृपया हरेः। श्रीपद्मपुराणे पृथुनारदसंवादे सङ्कटनाशनं नाम विष्णुस्तोत्रम्। श्रीविष्णोर्पणमस्तु। ॐ श्रीविष्णवे नमः। श्रीसङ्कष्टनाशनं विष्णुस्तोत्रम्। नारद उवाच पुनर्दैत्यं समायान्तं दृष्ट्वा देवाः सवासवाः भयप्रकम्पिताः सर्वे विष्णुं स्तोतुं प्रचक्रमुः। देवा ऊचुः नमोऽस्य कूर्मादिनानास्वरूपैः सदा भक्तकार्योद्यतायार्तिहन्त्रे विधात्रादिसर्गस्थितिध्वंसकर्त्रे गदाशङ्खपद्मारिहस्ताय तेस्तु रमावल्लभायासुराणां निहन्त्रे भुजङ्गारियानाय पीताम्बराय मखादिक्रियापाककर्त्रे विकर्त्रे शरण्याय तस्मै नतः स्मो नतः स्मः। नमो दैत्यसन्तार्पितामर्त्यदुःखा चलध्वंसदम्भोलये विष्णवे ते भुजङ्गेश तल्पेश यायार्कचन्द्र द्विनेत्राय तस्मै नतः स्मो नतः स्मः। नारद उवाच सङ्कष्टनाशनं नाम स्तोत्रमेतत्पठेन्नरः स कदाचिन्न सङ्कष्टैः पीड्यते कृपया हरेः। श्रीपद्मपुराणे पृथुनारदसंवादे सङ्कटनाशनं नाम विष्णुस्तोत्रम्। श्रीविष्णोर्पणमस्तु। ॐ श्रीविष्णवे नमः। श्रीसङ्कष्टनाशनं विष्णुस्तोत्रम्। नारद उवाच पुनर्दैत्यं समायान्तं दृष्ट्वा देवाः सवासवाः भयप्रकम्पिताः सर्वे विष्णुं स्तोतुं प्रचक्रमुः। देवा ऊचुः नमोऽस्य कूर्मादिनानास्वरूपैः सदा भक्तकार्योद्यतायार्तिहन्त्रे विधात्रादिसर्गस्थितिध्वंसकर्त्रे गदाशङ्खपद्मारिहस्ताय तेस्तु
रमावल्लभाय सुराणां निहन्त्रे भुजङ्गारियानाय पीताम्बराय मखादिक्रियापाककर्त्रे विकर्त्रे शरण्याय तस्मै नतः स्मो नतः स्मः। नमो दैत्यसन्तार्पितामर्त्यदुःखा चलध्वंसदम्भोलये विष्णवे ते भुजङ्गेश तल्पेश यायार्कचन्द्र द्विनेत्राय तस्मै नतः स्मो नतः स्मः। नारद उवाच सङ्कष्टनाशनं नाम स्तोत्रमेतत्पठेन्नरः स कदाचिन्न सङ्कष्टैः पीड्यते कृपया हरेः। श्रीपद्मपुराणे पृथुनारदसंवादे सङ्कटनाशनं नाम विष्णुस्तोत्रम्। श्रीविष्णोर्पणमस्तु। ॐ श्रीविष्णवे नमः। श्रीसङ्कष्टनाशनं विष्णुस्तोत्रम्। नारद उवाच पुनर्दैत्यं समायान्तं दृष्ट्वा देवाः सवासवाः भयप्रकम्पिताः सर्वे विष्णुं स्तोतुं प्रचक्रमुः। देवा ऊचुः नमोऽस्य कूर्मादिनानास्वरूपैः सदा भक्तकार्योद्यतायार्तिहन्त्रे विधात्रादिसर्गस्थितिध्वंसकर्त्रे गदाशङ्खपद्मारिहस्ताय तेस्तु रमावल्लभाय सुराणां निहन्त्रे भुजङ्गारियानाय पीताम्बराय मखादिक्रियापाककर्त्रे विकर्त्रे शरण्याय तस्मै नतः स्मो नतः स्मः। नमो दैत्यसन्तार्पितामर्त्यदुःखा चलध्वंसदम्भोलये विष्णवे ते भुजङ्गेश तल्पेश यायार्कचन्द्र द्विनेत्राय तस्मै नतः स्मो नतः स्मः। नारद उवाच सङ्कष्टनाशनं नाम स्तोत्रमेतत्पठेन्नरः स कदाचिन्न सङ्कष्टैः पीड्यते कृपया हरेः। श्रीपद्मपुराणे पृथुनारदसंवादे सङ्कटनाशनं नाम विष्णुस्तोत्रम्। श्रीविष्णोर्पणमस्तु। ॐ श्रीविष्णवे नमः।